ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ नमो भगवते वासुदेवाय। अथ षड्विंशोऽध्याय। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतिर्गुणैः। ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णयेतत्ते हृदयग्रन्थिवेदनम्। अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यगधामा स्वयं ज्योतिर्विश्वं येन समन्वितं स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदृच्छयैवोपगता मभ्यपद्यत लीलया गुणैर्विचित्रः सृजतिं स्वरूपः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः स इह ज्ञानगूहया एवं परा विद्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं भवत्या कर्तुरीशस्य साक्षिणो निवृत्तात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परं। देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तमः ब्रूहि कारणयोरस्य सदसच्चा यदात्मकं। श्रीभगवानुवाच यत्तत्त्रिगुणमव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुः रविशेषं विशेषवत् पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिर्दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः महाभूतानि पञ्चैव भूरापुग्निर्मरुन्नवः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे इन्द्रियाणि दश श्रोत्रं त्वग्दृग्रसननासिकाः वाक्परौ चरणौ मेढ्रं पायुर्दशमौच्यते मनोबुद्धिरहङ्कारश्चित्तमित्यन्तरात्मकं चतुर्धा लक्ष्यते वेदो वृत्त्या लक्षणरूपया एतावानेव संख्यातो ब्रह्मणः सगुणस्य सन्निवेशो मया प्रोक्तो यकालः पञ्चविंशकः प्रभावं पौरुषं प्रावो कालमेके यतो भयम् अहङ्कार विमूढस्य कर्तुः प्रकृतिमीश प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यतः स भगवान् काल इत्युपलक्षितः अन्तः पुरुषरूपेण कालरूपेण यो बहिः समन्वेते स सत्त्वान् भगवान् आत्ममायया दैवात्क्षुभितधर्मिण्यां स्वस्यां योनौ परा पुमान् आधत्त वीर्यं शाश्वत महत्तत्त्वं निर्णयमयम्
विश्वमात्मागतं व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसा पिबति ब्रह्मात्मा प्रश्वापनं तमः यत्तत् सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदाहुर्वासुदेवाख्यं चित्तं तन्मादात्मकं स्वच्छत्वमविकारित्वं शान्तस्त्वमिति चेतसः वृत्तिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परा महतत्त्वविकुर्बाणाद् भगवद्वीर्यसम्भवाद् क्रियाशक्तिरहङ्कारस्य त्रिविधः समपद्यते वैकारिकस्तैजसश्च तामसश्च यतो भवान् मनसश्चेन्द्रियाणां च भूतानां मातात्मभिः सहस्रशिरसं साक्षात् द्यमनन्तं प्रचक्ष्यते शङ्कर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरविभुणत्वमिति वा स्यादहङ्कृते वैकारिकादविकुर्वाणान् मनस्तत्त्वमजायते यस्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः यद्विदुर्यानिरुद्धाख्यं ऋषिकाणामधीश्वरं शारदिन्दीवरश्यामं सम्राध्यं योगिभिः शनैः तैजसा तु विकुर्वाणाद् बुद्धितत्त्वमभूतिष्यति द्रव्यस्फुरणविज्ञानमिन्द्रियाणामनुग्रहाय संशयोऽथ विपर्यासो निश्चयः स्मृतिरेव च स्वाप इत्युच्यते बुद्धिर्लक्षणं वृत्तितः पृथग् तैजसानिन्द्रियाणेव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिर्बुद्धिर्विज्ञानशक्तितः तामसा च विकुर्वाणाद् भगवद्वीर्यचोदितात् शब्दमात्रमभूत्तस्मान् न वा श्रोत्रं तु शब्दगम् अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नवसु लक्षणं कवयो विदुः भूतानां छिद्रदातृत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मधिष्ण्यत्वं नवसो वृत्तिलक्षणं नवसा शब्दतन्मात्राद् कालगत्या विकुर्वतः स्पर्शो भवततो वायुस्त्वक्स्पर्शस्य च संग्रहः मृदुत्वं कठिनत्वं च शैत्यमुष्णत्वमेव च एतत् स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नवश्वतः चालनं व्यूहनं प्राप्तिर्नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणामात्मत्वं वायोः कर्मा विलक्षणं वायोश्च स्पर्शतन्मात्रा ध्रुपं दैवेरितायदभुत् समुत्थितं ततस्तेजश्चक्षुरूपोपलम्बनं द्रव्याकृतित्वं गुणता व्यक्तिसंस्थात्वमेव च तेजस्त्वं तेजसा साध्वी रूपमात्रस्य वृत्तयः द्यूतनं पचनं पानं मदनं हिममर्दनं तेजसो वृत्तयस्त्वेता शोषणं श्रोत्रिडेव च रूपमात्राद् विकुर्वाणात् तेजसो दैव चोदितात् रसमात्रमभूत्तस्मात् दम्भो जिह्वा रसग्राह कषायो मधुरस्तिक्तः क्वट्वं ल इति नैकधा भौतिकानां विकारेण रस एको विविद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनन्दनं तापापनोदो भूयस्त्वमम्बसो वृतयस्त्विमाः रसमात्राद् विकुर्वाणात् दम्भसो दैव चोदितात् गन्धमात्रमभूत्तस्मात्
पृथिवीघ्राणस्तु गन्धगः करम्भपूतिसौरभ्य शान्तो ग्राम्लादिभिः पृथग् द्रव्यावयवैषम्याद् गन्ध एको विविद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणं नभो गुणविशेषोऽर्थो यस्य तत्श्रोत्रमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद्दर्शनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य स घ्राण उच्यते परस्य दृश्यते धर्मो यः परस्मिन् समन्वयात् अतो विशेषो भावान् भूमावेवोपलक्ष्यते एतान् संहत्य यदा महदादीनि सप्त वै कालकर्म गुणोपेतो जगदादिरुपाविशति ततस्तेनानुवेदेभ्यो युक्तेभ्योऽण्डमचेतनम् उत्थितं पुरुषो यस्मात् दुदतिष्ठदशौ विराट एतदण्डं विशेषाख्यं क्रमवृद्धिर्दशोत्तरैः तोयादिभिः परे प्रीतं प्रधानेन मृतरेवै यत्र लोकावितानोऽयं रूपं भगवतो हरेः हिरण्मया दण्डकोशात् दुत्थाय सलिले शयादै तमाविश्य महादेवो बहुधा निर्विभेदकम् निराविद्यतास्य प्रथमं मुखं बाणे ततो भवति बाण्यावह्निरथो नाशे प्राणो तो घ्राणयेतयो घ्राणदवायुरविद्येता मक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यविद्येतां कर्णौ श्रोत्रं ततो दिशा निर्विभेद विराजस्त्वं ग्रोमश्मश्रुवादयस्ततः तथा ओषादयश्चासन् शिष्णं निर्विविधे ततः ऋतस्तस्मादापारन् निरभिद्य तवैगुदं गुदादपानुपानाश्च मृत्युर्लोकभयङ्करः हस्तौ च निरभिद्येतां बलं ताभ्यं ततश्वराडै पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः नाट्योश्च निरविद्यन्ते ताभ्यो लोहितमावृतं स्नद्यस्ततः समभवन् नुदरं निरविद्यतः क्षुद्पिपासे ततः स्यातां समुद्रस्तेरतयोरबुध अथाश हृदयं भिन्नं हृदयान्मम उत्थितं मनसश्चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पतिः अहङ्कारस्ततो रुद्रश्चित्तं चैत्यसस्ततो भवति एते ह्यभ्युत्थिता देवा नैवास्योत्थापने सकन् पुनराविविशोकानि त्वमुत्थापयितुं क्रमात् वह्निर्वाचा मुखं भेजे नोदतिष्ठत्तदा विराट् घ्राणेन नासिके वायुर्नोदतिष्ठ तदा विराट् अक्षिणी चक्षुषादित्यो नोदतिष्ठत्तदा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठ तदा विराट् त्वचं रोमाविरोषध्यो नोदतिष्ठत्तदा विराट् रेतसा शिश्नमापस्तु नोदतिष्ठत्तदा विराट् गुदं मृत्युरपारेण नोदतिष्ठत्तदा विराट् अस्ताविन्द्रो बलेनैव नोदतिष्ठत्तदा विराट् विष्णुर्गत्यैव चरणौ नोदतिष्ठत्तदा विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत्तदा विराट् क्षुत्रिव्यामुदरं सिन्धुर्नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्तदा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तदा विराट् रुद्रो भीमत्या हृदयं
नोदतिष्ठति तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्रविशद्यदा विराट् तदेव पुरुषः सलिलाद् उदतिष्ठत यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोधियः प्रभवन्ति विनायेन नोत्थापयितुमो यशा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यातमनि चिन्तयेत्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिले तत्त्वसमम्नाये षड्विंशोऽध्यायः।